भगवान भोलेनाथ जी का ऐसा अद्भुत चमत्कारी मंत्र जिसको सुनने के बाद आपके घर में धन की वर्षा होगी और आपके मन में शांति ही शांति होगी और आपका पूरा घर परिवार शांति ही शांति पनाप जाएगी। भगवान भोलेनाथ जी का गुप्त चमत्कारी मंत्र जिससे आपका मन विचलित रहता होगा, तो मंत्र को सुनने के बाद आपका मन बहुत ही ज्यादा प्रसन्न हो जाएगा और आपका बिगड़ा हुआ काम भी बन जाएगा। ऐसा चमत्कारी मंत्र महादेव जी का सृष्टि में उपचार किया जाता है और अगर आप भी इस मंत्र को 108 बार जप कर लेते हो तो आपके घर में सुख शांति तुरंत आ जाएगी और आपके बिगड़े हुए सभी काम पूरे होने लगेंगे और आपका मन भी प्रसन्न हो जाएगा। और अगर आपके घर में लड़ाइयाँ और झगड़े होते रहते हैं तो इस मंत्र के उपचार के बाद आपके सभी लड़ाई झगड़ा होने बंद हो जाएंगे, जिससे आपका कमाया हुआ धन भी बचेगा और आपके घर में सुख शांति वापस से आने लगेगी। तो चलिए इस मंत्र को श्रवण करते हैं। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये। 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 सानन्दमानन्दबने वसन्तं आनन्दकन्दं
हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने
दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं
शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं
वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम्
आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये।
सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं
श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं
वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने
दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दबने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं
शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं
नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तं
आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हदपादपरन्दं वाराणसीनाथं नाथनाथं श्रीवृषुनाथं शरणं प्रपद्ये